श्रीस्तोत्रम् पुष्कर उवाच राज्यलक्ष्मीस्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजा जयार्थं स्तुतिमाचरेत् इन्द्र उवाच नमस्ये सर्वलोकानां जननीमब्धिसम्भवाम् श्रियमुन्निद्रपाद्माक्षिं विष्णुवक्षस्थलस्थिताम् त्वं सिद्धिस्त्वं स्वधा स्वाहा सुधा त्वं लोकपावनी सन्ध्या रात्रिः प्रभाभूतिर्मेधा श्रद्धा सरस्वती यज्ञविद्या महाविद्या गुह्यविद्या च शोभने आत्मविद्या च देवि त्वं विमुक्तिफलदायिनी आन्वीक्षिकी त्रयी वार्ता दण्डनीतिस्त्वमेव च सौम्या सौम्यैर्जगद्रूपैस्त्वयतद्धेवि पूरितं का त्वन्या त्वामृते देवी सर्वयज्ञमयं वपुः आद्यास्ते देवदेवस्य योगिचिन्त्यं गदावृतः त्वया देवी परित्यक्तं सकलं भुवनत्रयं विनष्टप्रायमभवत् त्वयोदानीं समेधिकं दारः पुत्रास्तथागारम् सुहृद्धान्यथनादिकं भवत्येतन्महाभागे नित्यं त्वदीक्षणानृणां शरीरारोग्यमैश्वर्यमरिपक्षक्षयः सुखम् देवी त्वद्दृष्टिदृष्टाणां पुरुषाणां न दुर्लभं त्वमम्बा सर्वभूतानां देवदेवो हरिः पिता त्वयै तद्विष्णुना चाम्बा चराचरं। मानं कोशं तथा गोष्ठं मा, मा, मा शरीरम् कलत्रम् च त्यजेथा सर्वपावनी मा मा सुहृद्वर्गान् मा मा विभूषणम् त्यजेथा मम देवस्य विष्णोर्वक्षस्थलालये सत्त्वेन सत्यशौचाभ्याम् तथा शीलाद्विगुणै त्यजन्ते ते नरः सद्यः सत्यक्ताये त्वया मले त्वयावलोकितः सद्य शीलाद्यैरखिलैर्गुणैः कुलेश्वर्यैश्च युज्यन्ते पुरुषा निर्गुणा अपि स श्लाघः स गुणी धन्यः सकुलीनः स बुद्धिमान् सशूरः स च विक्रान्तो यस्त्वया सद्यो वैगुण्यमायन्ति शीलाध्यासकला गुणा पराङ्मुखी जगद्धात्री यस्य त्वम् विष्णुवल्लभे न ते वर्णयितुम् शक्ता जिह्वापि वेदसः देवि पद्माक्षी मास्मांस्ताक्षिः कदाचन पुष्कर उवाच एवम् स्तुता ददौ श्रीश्च वरमिन्द्राय चेप्सितम् सुस्थिरत्वम् च राज्यस्य सङ्ग्रामविजयादिकम् स्वस्तोत्रपाठश्रवणकर्तॄणाम् भुक्तिमुक्तिदम् श्रीस्तोत्रम् सततम् तस्मात्पटेच्छ शृणुयान्नरः इत्यग्निपुराणे सप्तत्रिंशदधिकद्विशततमोऽध्याये श्रीस्तोत्रम्